रचयन्ति काञ्चन शकुन्तः सम्प्रतिशाखं यत्र कुलायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयम् अपि सत्यमहिंसा धर्म आस्पदं दधते प्रतिपदमेयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं जय भारती जय भारती जय भारती जय भारती यमवनीसा ऋषिमुनिव्रजो मालां जपतीश्वर नाम्ना हरि ओं हरि ओं हरि ओं हरि ओं बालोऽस्ति मोहनः प्रत्येकं बालाराधाय धाम्ना बालाराधाय धाम्ना सर्वादौ कुरुते रविरावर्तं यत्रागतः स्वकीयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं गङ्गा यमुना प्रवहन्ति यत्र वै कृष्णा सह कावेरी या उत्तरदक्षिणपूर्वपश्चिमान् पाययन्ति सुधावारी फलपुष्पाणीदं क्वचित् प्रसूते तनुते केसरकायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं रचयन्ति काञ्चन शकुन्तः स्वं प्रतिशाखं यत्र कुलायं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं मम भारतदेशः सोऽयं। धन्यवाद।